जयपुर से विशेष माता जी की कथा में अपनी भावना, अपनी भक्ति समर्पित करने पधारे हमारे आदरणीय भुआसा। विरोधी क्षत्रिय संघ हो या कोई भी हमारे ऐसा सामाजिक कार्य, आप सदैव अग्रणी रहते हैं। और विशेषकर हमारे निवेदन पर आपने एक दिन का अपना स्टे भी बढ़ाया, इसके लिए हम बहुत आपको साधुवाद देते हैं। एक बार जोरदार तालियों से मैं निवेदन करूंगा आदरणीय कमोद राठौर जी से कि आप मंच पर आए और 108 पुष्पों से माता जी की अर्चना कर। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। बोली श्री करणी मात की। ओम सती नमः, ओम साधवी नमः, ओम भवप्रीता नमः, ओम भवानी नमः, ओम भवमोचनी नमः, ओम आर्या नमः, ओम दुर्गा नमः, ओम जया नमः, ओम आद्या नमः, ओम त्रिनेत्र नमः, ओम शूलधारिणी नमः, ओम पिनाकधारिणी नमः, ओम चित्रा नमः, ओम चंद्रघंटा नमः, ओम महातपः नमः, ओम मनः नमः, ओम बुद्धिः नमः, ओम अहंकारा नमः, ओम चित्तरूपा नमः, ओम चिता नमः, ओम चितिः नमः, ओम सर्वमन्त्रमयी नमः, ओम सत्ता नमः, ओम सत्यानंद स्वरूपिणी नमः, ओम अनंता नमः, ओम भाविनी नमः, ओम भाव्या नमः, ओम भव्या नमः, ओम अभव्या नमः, ओम सदा गतिः नमः, ओम शांभवी नमः, देवमाता नमः, ओम चिंता नमः, ओम रत्नप्रिया नमः, ओम सर्वविद्या नमः, ओम दक्षकन्या नमः, ओम दक्षयज्ञविनाशिनी नमः, ओम अपर्णा नमः, ओम अनेकवर्णा नमः, ओम पाटला नमः, ओम पाटलावती नमः, ओम पाटंबरपरिधाना नमः, ओम कलामञ्जररञ्जनी नमः, ओम अमेय नमः, ओम विक्रमा नमः, ओम क्रूरा नमः, ओम सुंदरी नमः, ओम सुरसुंदरी नमः, ओम वनदुर्गा नमः, ओम मातंगी नमः, ओम मतंगमुनि पूजिता नमः, ओम ब्राह्मी नमः, ओम माहेश्वरी नमः, ओम ऐन्द्री नमः, ओम कौमारी नमः, ओम वैष्णवी नमः, ओम चामुंडा नमः, ओम वाराही नमः, ओम लक्ष्मीः नमः, ओम पुरुषाकृतिः नमः, ओम विमलोत्कर्षणी नमः, ओम ज्ञाना नमः, ओम क्रिया नमः, ओम नित्या नमः, ओम बुद्धिदा नमः, ओम बहुला नमः, ओम बहुल प्रेमा नमः, ओम सर्ववाहन वाहना नमः, निशुंभ शुंभ हननी नमः, ओम महिषासुरमर्दनी नमः, ओम मधुकैटवहन्त्रे नमः, ओम चण्डमुण्ड विनाशिनी नमः, ओम सर्वासुर विनाशाय नमः, ओम सर्वदानवघातनी नमः, ओम सर्वशास्त्रमयी नमः, ओम सत्या नमः, ओम सर्वास्त्रधारिणी नमः, ओम अनेकशस्त्रहस्ता नमः, ओम अनेकास्त्रधारिणी नमः, ओम कुमारी नमः, ओम एककन्या नमः, ओम कैशोरी नमः, ओम युवती नमः, ओम यतिः नमः, ओम अप्रौढ़ा नमः, ओम प्रौढ़ा नमः, ओम वृद्धमाता नमः, ओम बलप्रदा नमः, ओम महोदरी नमः, ओम मुक्तकेशी नमः, ओम घोररूपा नमः, ओम महाबला नमः, ओम अग्निज्वाला नमः, ओम रौद्रमुखी नमः, ओम कालरात्रि नमः, ओम तपस्वनी नमः, ओम नारायणी नमः, ओम भद्रकाली नमः, ओम विष्णुमाया नमः, ओम जलोदरी नमः, ॐ शिवदूती नमः, ॐ कराली नमः, ॐ अनंता नमः, ॐ परमेश्वरी नमः, ॐ कात्यायनी नमः, ॐ सावित्री नमः, ॐ प्रत्यक्षा नमः, ॐ ब्रह्मवादिनी नमः।